प्रधानमंत्री नरेंद्र मोदी प्रायः सपादैकलक्षकोटिमुद्रायाः सेमीकण्डक्टर इत्येतस्याः परियोजनायाः शिलान्यासं समाचरेत्। दृश्यश्रव्यप्रणालिकया इंडियाज़ टेकेड चिप्स फॉर विकसित भारत इत्येतस्मिन् कार्यक्रमे सहभागितां समाचर्य युवजनान् अपि सम्बोधयेत् प्रधानमन्त्री। लोकसभा निर्वाचनस्य घोषणायाः प्राक् केन्द्रीय मन्त्रिमण्डलस्य महत्त्वपूर्णोपवेशनम् अद्य आयोज्यते। बृहत्तमनिर्णयानाम् अत्र सम्भावना। प्रधानमंत्री नरेंद्र मोदी अद्य 500 जनपदानां वंचितवर्गैः समं कुर्यात् संवादं। सामाजिकोत्थान जीविकाधारितस्य जनकल्याण वेव फलकस्य अपि शुभारम्भं कुर्यात् प्रधानमंत्री। राष्ट्रपतिपदासीनायाः द्रौपदी मुर्मू वर्यायाः मॉरिशस देशस्य प्रधानमन्त्रिणा समम् अद्य प्रतिनिधिमण्डलस्तरीया वार्ता। अनेकेषु महत्त्वपूर्णेषु सन्धिपत्रेषु भवेत् अत्र हस्ताक्षरणम्। अन्ताराष्ट्रिय वार्तासु नेपालदेशस्य राजनीत्याम् अद्य महत्त्वपूर्णं दिनं। प्रधानमन्त्री पुष्पकमल दहलः प्राप्नुयात् विश्वासमतम्। 75,200 सदस्यीय प्रतिनिधिसभायां न्यूनातिन्यूनम् 38,100 मतानाम् अस्ति आवश्यकता। अथ क्रीडावार्तासु यूएफा चैंपियंस लीग फुटबॉल इत्येतस्यां प्रतियोगितायाम् आर्सेनल बार्सिलोना इत्येतयोः दलयोः अद्भुतं प्रदर्शनम्। उपान्त्यचक्रीये द्वन्द्वे सुनिश्चितं दलेन द्वयेन एव स्थानम्। आर्सेनल इत्येतस्याः तावत् अन्तिमाष्टमे प्रवेशः। अभिवादने, अहमस्मि नारायण दत्तमिश्रः। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ विस्तृतीकृताः वार्ताः। प्रधानमंत्री नरेंद्र मोदी अद्य प्रातः 10:30 दृश्यश्रव्यप्रणालिकया इंडियाज़ टेकेड चिप्स फॉर विकसित भारत इत्येतस्मिन् कार्यक्रमे सहभागितां समाचरेत्। अत्रान्तरे प्रधानमंत्री प्रायः 7,00,00,कोटिमुद्रामितानां तिसॄणां सेमीकण्डक्टर इत्येतदाधृतानां परियोजनानाम् आधारशिलाम् अपि स्थापयेत्। सहैव प्रधानमंत्री देशस्य युवजनान् अपि सम्बोधयेत्। अवधेयास्पदमस्ति यत् प्रधानमन्त्रिणः विचारः एषः यत् भारतं सेमीकण्डक्टर इत्यस्य प्रारूप विनिर्माण प्रौद्योगिक्याः विकासदिशि वैश्विककेन्द्रत्वेन स्थापितं स्यात्, येन देशस्य युवानः आजीविकावसरान् प्राप्नुयुः। प्रधानमन्त्रिणः नरेंद्र मोदिनः एतेन उपक्रमेण गुजरातस्य धोलेरा इत्येतस्मिन् विशिष्टे निवेशक्षेत्रे सेमीकण्डक्टर इत्यस्य निर्माणस्य सौविध्यार्थम् आधारशिला स्थाप्यमाना अस्ति। प्रधानमंत्री नरेंद्र मोदी अद्य दृश्यश्रव्यतंत्र माध्यमेन वंचितवर्गेभ्यः ऋणसहायतां प्रापयितुं राष्ट्रव्यापी जनसम्पर्कपरिचायके एकस्मिन् कार्यक्रमे सहभागितां कुर्यात्। अत्रान्तरे प्रधानमंत्री मोदी सामाजिकोत्थान जीविकाधारितस्य पीएम सूरज इति जनकल्याणकारिणः राष्ट्रिय वेबफलकस्य शुभारम्भं कुर्यात्। अथ देशस्य वंचितवर्गेभ्यः 1,00,000 ऋणसहायतां प्रापयेत्। एतदतिरिच्य प्रधानमंत्री नरेंद्र मोदी अनुसूचित जाति जनजाति वर्गाणां स्वच्छता कार्यकर्तॄन् समेत्य वंचितसमूहानां विभिन्नानां प्राशासनिकयोजनानां लाभार्थिभिः समं संवादं कुर्यात्। सहैव प्रधानमंत्री एकां जनसभामपि सम्बोधयेत्। लोकसभा निर्वाचनस्य घोषणायाः प्राक् प्रधानमन्त्रिणः नरेंद्र मोदिनः प्रशासनस्य केन्द्रीय मन्त्रिमण्डलस्य महत्त्वपूर्णोपवेशनम् अद्य आयोजितं भवेत्। प्रधानमन्त्रिणः निवासे मध्याह्ने 12 आयोक्ष्यमाणे एतस्मिन् उपवेशने बृहत्तमनिर्णयानां स्वीकरणस्य सम्भावना अस्ति। प्रधानमंत्री नरेंद्र मोदी ह्यः अहमदाबादनगरे 1,00,00,कोटिरूप्यकाणाम् अधिकमूल्ययुतानां विकासपरियोजनानाम् उपायनानि देशवासिभ्यः अभ्यर्पितवान्। एतासु 85,000,कोटिरूप्यकान्विताः रेलमार्गपरियोजनाः अत्यधिकमाहात्म्यं भजन्ते। प्रधानमन्त्रिणा तावत् भारवाही रेलयानानि आलक्ष्य 2 नूतनौ खण्डौ राष्ट्राय समर्पितौ। एतयोः खण्डयोः माध्यमेन द्रुततररीतिसंयुतस्य भारवाही रेलगतपरिवहनस्य सौविध्येन देशः अन्वितः भविष्यति। एतत् सर्वम् अतिरिच्य प्रधानमन्त्रिणा रेलस्थानकेषु 50 प्रधानमन्त्री भारतीय जनौषधिकेन्द्राणि राष्ट्राय समर्पितानि।
रेल सञ्चालनगतां सुरक्षां कार्यक्षमतां च वर्धयितुं प्रधानमन्त्रिणा प्रायः 6,25,000 रेलस्थानकानाम् आंकिकीयं नियन्त्रणम् अपि आरब्धम्। प्रधानमन्त्रिणा एतत् समेत्य स्थानीयोत्पादानां स्थानीयशिल्पीनां च प्रचारार्थं 15तः अधिकानि वन स्टेशन वन प्रोडक्ट इत्याख्यान्वितानि पटलानि अपि प्रारब्धानि। प्रधानमन्त्री सहैव 75,900 स्थानकेषु सौरशक्तिसञ्चालनपराणि केन्द्राणि राष्ट्राय समर्पितवान्। असौ 10 संख्याकानां वन्दे भारत इत्याख्यायुतानां रेलयानानां प्रवर्तनमपि सहैव ह्यः विहितवान्। प्रधानमन्त्रिणा तावत् 4 वन्दे भारत इत्याख्यानां रेलयानानां विस्तारस्य अपि ह्यः एव प्रवर्तनं सम्पादितम्। प्रधानमन्त्री अत्र उक्तवान् यत् रेल सेवागतं जायमानं सुखदं परिवर्तनम् एव विकसितभारतस्य आश्वस्तिमात्रम्। तेन कथितं यत् विकासकार्याणाम् उद्देश्यं प्रशासनसङ्घटनं न प्रत्युत देशस्य विनिर्माणमात्रम् इति। रेलवे का ये कायाकल्प नए निवेश और निवेश से नए रोजगार की भी गारंटी दे रहा है। साथियों, हमारे इन प्रयासों को कुछ लोग चुनावी चश्मे से देखने की कोशिश करते हैं। हमारे लिए ये विकास कार्य सरकार बनाने के लिए नहीं, ये विकास कार्य सिर्फ और सिर्फ देश बनाने का मिशन है। पहले की पीढ़ियों ने जो कुछ भुगता वो हमारे नौजवानों और उनके बच्चों को नहीं भुगतना पड़ेगा, और ये मोदी की गारंटी है। रेलमन्त्री अश्विनी वैष्णवः रेल सेवा सम्बद्धानां विविध परियोजनानां प्रधानमन्त्रिणा प्रदीयमाने उपायनक्रमे निरूपितवान् यत् प्रधानमन्त्री नरेन्द्र मोदी 14.2-तमे वर्षे केन्द्रप्रशासनगतम् उत्तरदायित्वं स्वीकृत्य उच्चक्षमतागतिसंयुतानां रेलमार्गाणां विषये अधिकं ध्यानं दत्तवान्। अत एव विगतेषु 10 वर्षेषु भारते 250 किलोमीटर परिमितविशेष रेलमार्गाणां निर्माणं जातमस्ति इति। 2014 में प्रधानमंत्री श्री नरेंद्र मोदी जी ने देश की जिम्मेदारी संभाली। देश की जिम्मेदारी संभालते ही फ्रेट कॉरिडोर पर फोकस किया, काम में तेजी आई और देखते ही देखते ये प्रोजेक्ट जमीन पर दिखने लगा। 2014 से 2024 के इन 10 वर्षों में प्रधानमंत्री श्री नरेंद्र मोदी जी ने 2,500 किलोमीटर का फ्रेट कॉरिडोर बनाया। फर्क साफ है, 2004 से 2014 0 किलोमीटर, 0 किलोमीटर, 2014 से 2024 2,500 किलोमीटर से ज्यादा। आज प्रतिदिन 300 से अधिक गाड़ियां इस फ्रेट कॉरिडोर पे चल रही है और उसका लाभ पूरे देश को मिल रहा है। राष्ट्रपति पदासीना द्रौपदी मुर्मुः मॉरिशस देशस्य यात्रायामस्ति। तत्र राष्ट्रपतिः ह्यः मॉरिशस देशस्य प्रधानमन्त्रिणा समं प्रतिनिधिमण्डलस्तरीयां वार्तां वस्तुतः समाचरितवती। अद्य अपि वार्ता तस्याः तेन सह अस्ति। अत्रान्तरे अनेकेषु महत्त्वपूर्णेषु सन्धिपत्रेषु हस्ताक्षरणं भवितुं शक्नोति। प्रधानमन्त्री नरेन्द्र मोदी ह्यः साबरमत्याश्रमस्य भ्रमणं विहितवान्। तत्र सम्प्राप्य असौ महात्मगान्धिप्रतिमाम् उद्दिश्य श्रद्धाञ्जलिं समर्पितवान्। इतः पश्चात् प्रधानमन्त्री आश्रमगतां विस्तारपरियोजनापरां प्रदर्शनीम् अपि निरीक्षितवान्। प्रधानमन्त्री सम्बद्धानां कार्ययोजनानां विवरणानां विषये अपि तत्र परिपृच्छाम् अनुष्ठितवान्। प्रधानमन्त्रिणा तावत् तत्र आश्रमे पादपारोपणम् अपि विहितम्। प्रधानमन्त्रिणा गान्ध्याश्रमस्मारकस्य महत्त्वाधायि योजनायाः शुभारम्भः अपि ह्यः कृतः। अत्र आश्रमस्य वर्तमानकालिकस्य 5 प्रहलमितस्य क्षेत्रस्य विस्तारः 55 प्रहलपरिधिं यावत् भविष्यति। एतदतिरिक्तं गान्धिनिवासस्थानं, हृदयकुञ्ज इत्येतत् समेत्य 20 भवनानां संरक्षणं, 13 भवनानां नवीनीकरणं, भवनत्रयस्य च पुनरुद्धारीकरणं च भविष्यति। एषा परियोजना सर्वेषु महात्मगान्धिप्रतिपादितां शिक्षां प्रतिबिम्बयितुं
साहाय्यं विधास्यति। महत्वाधायि योजनायां तावत् पुस्तकालयस्य अभिलेखागारस्य च स्थापना अपि अन्तर्भूता अस्ति इति अवधातव्यम्। बीजेपी जेजेपी इत्येतयोः दलयोः संयुत्या निर्मितं हरियाणा राज्यगतं प्रशासनं भग्नं जातमस्ति। मुख्यमंत्री मनोहर लालः स्वकीय सम्पूर्णमन्त्रिमण्डलेन सह सामूहिकं त्यागपत्रं दत्तवान्। वस्तुतः लोकसभा निर्वाचनम् आलक्ष्य हरियाणा राज्ये सम्बद्धे आसनगत सहभागिता विषये द्वयोः दलयोः मध्ये सहमतिः न जाता। नवत्यासनायुतायां हरियाणा विधानसभायां बीजेपी इत्येतस्य दलस्य 41 विधायकाः, जेजेपी इत्येतस्य दलस्य 10 विधायकाः, कांग्रेस इत्येतस्य दलस्य च 31 विधायकाः सन्ति। एतेन सह बीजेपी इत्येतस्य दलस्य पार्श्वे 6 संख्याकानां निर्दलीयानां एचएलपी इत्येतस्य दलस्य च विधायकस्य एकस्य अपि समर्थनम् अस्ति। विश्वस्यते यत् जेजेपी इत्येतेन दलेन विना अपि बीजेपी इत्यस्य पार्श्वे साम्प्रतमपि 48 विधायकानां समर्थनं स्यादेव। केन्द्रप्रशासनेन नागरिकता संशोधनाधिनियमस्य अधिसूचना प्रवर्तिता अस्ति। अधिसूचनायाः प्रकाशनानन्तरं देशे सर्वत्र नागरिकता संशोधनाधिनियमस्य प्रभावे आनीतः अस्ति। पश्चिमबङ्गालस्य मधुवा समुदायः बहुकालं यावत् एतस्य अधिनियमस्य प्रतीक्षां कुर्वन् आसीत्। मधुवा समुदायस्य जनाः तावत् अधिनियमविशेषस्य एतस्य प्रवर्तनमुद्दिश्य प्रसन्नतामपि प्रकटितवन्तः। केन्द्रीय सूचना प्रसारण मंत्री अनुराग सिंह ठाकुरः नागरिकता संशोधनाधिनियमस्य विषये उक्तवान् यत् एतस्य प्रवर्तनेन देशस्य तादृशाः जनाः लाभान्विताः भवेयुः येभ्यः नागरिकतावाप्तये 70 वर्षावधिकं प्रतीक्षणं कृतम् इति। नेपालदेशस्य राजनीत्याम् अद्य महत्वपूर्णं दिनमस्ति। प्रधानमन्त्री पुष्पकमलदहल प्रचण्डः विश्वासमतं प्राप्नुयात्। तत्र 75+ सदस्यीय प्रतिनिधिसभायां न्यूनातिन्यूनम् 38 मतानाम् आवश्यकता अस्ति इति अवधातव्यम्। इंडियन प्रीमियर लीग इत्यस्य नाम IPL इत्यस्य आरम्भात् पूर्वं BCCI इत्येतेन क्रीडकानां चिकित्सा सुष्ठुता विषयकम् अद्यतनं विवरणं प्रकाशितम् अस्ति। ऋषभ पंत इत्यसौ 14 मासानां चिकित्सापरायाः पुनर्वासादि प्रक्रियायाः अनन्तरं पूर्णतया सम्यक् इति घोषितः अस्ति। विज्ञातमेव तथ्यम् एतत् यत् सपादैकवर्षपूर्वं ऋषभ पंत इत्यसौ मार्गगत दुर्घटनायां गम्भीररूपेण व्रणितः जातः आसीत्। तावत् पुनरपि शारीरिकं सौष्ठवं समर्ज्य असौ ऐषमः IPL इत्येतस्यां प्रसिद्धायां 20x20 क्षेपचक्रीयायां क्रिकेट क्रीडा प्रतियोगितायां पुनरपि पूर्ववत् क्रीडन् दृश्येत इति सर्वतः विश्वस्यते। एतत् वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।